ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ ಇವತ್ತು ಶ್ರಾವಣ ಮಾಸದ ನಾಲ್ಕನೇ ಶುಕ್ರವಾರ ಹಾಗೂ ಈ ದಿನ ಒಂದು ಅತ್ಯಂತ ಶುಭ ಯೋಗವಾದ ಧೃತಿಯೋಗವು ಬಂದಿದೆ ಈ ಶುಭ ಶುಕ್ರವಾರ ನಾವು ಶ್ರೀಲಕ್ಷ್ಮಿತಾಯಿಯ ಒಂದು ಶುಭ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ ಈ ಮಂತ್ರವನ್ನು ಸಾಕ್ಷಾತ್ ಶಿವದೇವರೇ ಹೇಳಿರುವುದು ಮತ್ತು ಈ ಮಂತ್ರವನ್ನು ಇಂದು ಭಕ್ತಿಯಿಂದ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಮುಂದಿನ ಕೋಟಿ ಜನ್ಮಗಳಲ್ಲೂ ಕೂಡ ದರಿದ್ರತೆ ಕಾಡುವುದಿಲ್ಲ ವ್ಯಾಪಾರದಲ್ಲಿ ವೃದ್ಧಿಯಾಗುತ್ತದೆ ಸಾಲ ಬಾಧೆ ದೂರವಾಗುತ್ತದೆ ಮತ್ತು ಆಕಸ್ಮಿಕ ಧನಲಾಭವಾಗುತ್ತದೆ ಈ ಮಂತ್ರವನ್ನು ಯಾವ ಭಕ್ತರು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ ನೂರ ಎಂಟು ಬಾರಿ ಪ್ರತಿ ಶುಕ್ರವಾರ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡುತ್ತಾರೋ ಅವರಿಗೆ ಹಣದ ಅವಶ್ಯಕತೆ ಇದ್ದಾಗ ಹಣವು ಕೈ ಸೇರುತ್ತದೆ ಹಾಗಾಗಿ ತಪ್ಪದೆ ಈ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿ ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ ಅರೆತಲೆನೋವಿನ ಸಮಸ್ಯೆ ಇರುವವರು ಈ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ ಎಕ್ಕದ ಬೇರಿನ ಚೂರ್ಣವನ್ನು ಕೆಂಡದ ಮೇಲೆ ಹಾಕಿಕೊಳ್ಳಿ ನಂತರ ಕೆಂಡದಿಂದ ಬರುವ ಹೊಗೆಯನ್ನು ಮೂಗಿನ ಮೂಲಕ ತೆಗೆದುಕೊಳ್ಳಿ ಈ ರೀತಿ ಮಾಡುವುದರಿಂದ ಅರೆತಲೆನೋವು ನಿವಾರಣೆಯಾಗುತ್ತದೆ ಬಂಧುಗಳೇ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ ಮಂತ್ರ ಶ್ರವಣ ಮಾಡುವಾಗ ಕಾಪಾಡಮ್ಮಾ ಲಕ್ಷ್ಮಿತಾಯಿ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ ದാരിദ്ര್ಯ ಮೋಚನಂ ನಾಮ ಸ್ತೋತ್ರಮಂ ಬಾಪರಂ ಶತಂ ಏನ ಶ್ರೀಯಮವಾಪ್ನೋತಿ ಕೋಟಿ ಜನ್ಮದರಿದ್ರತಃ ದാരിദ്ര್ಯ ಮೋಚನಂ ನಾಮ ಸ್ತೋತ್ರಮಂ ಬಾಪರಂ ಶತಂ येन श्रियमवाप्नोति कोटि जन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्मदरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्मदरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटि जन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्रमम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्मदरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्मदरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटि जन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटि जन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटि जन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्मदरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्रमम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्रमम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र शतम् येन श्रियमवाप्नोति कोटि जन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्मदरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटि जन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटि जन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटि जन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्मदरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्मदरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्रमम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटि जन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनं नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनं नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटि जन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटि जन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र शतम् येन श्रियमवाप्नोति कोटि जन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरम् शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटि जन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटि जन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटि जन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटि जन्म दरिद्रतः दारिद्र्यमोचनम् नाम स्तोत्र मम्बापरं शतम् येन श्रियमवाप्नोति कोटिजन्म दरिद्रतः